षण्णवतितमं दशकम् त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन्नक्षराणामकारः तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनते यः नागानामस्यनन्तः सुरसरिदपि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वम् क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थः भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वम् नास्त्यन्तस्त्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानम् यदिह भवदृते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमाणाम् श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते सत्तास्फूर्ति प्रियत्वात्मकमखिलपदार्थेषु भिन्नेषु निर्मूलं विश्वमूलं परममहमिति त्वत्विबोधं विशुद्धं ज्ञानं कर्मापि भक्तिस्त्रितयमिह भवत्प्रापकं तत्र तावत् निर्विण्णाम विषयैः भवेद् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगस्त्वैः विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्तास्त्वयि च धृतरसा भक्तियोगो ह्यमीषा ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशान्मर्त्यलोके लभन्ते तत्रैव जन्म स्पृहयति भगवन्नाकगो नारको वा आविष्टं मां तु दैवाद् भवजलनिधिपोतायिते मर्त्यदेहे त्वं कृत्वा कर्णधारम् गुरुमनुगुणवातायितस्तारयेथाः अव्यक्तं मार्गयन्तः श्रुतिभिरपि न यैः केवलज्ञानलुब्धाः क्लिश्यन्तेतीव सिद्धिं बहुतरजनुषामन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफले नन्वयं भक्तियोगः त्वामूलादेव हृद्यस्त्वरितमयि भवत्प्रापको वर्धता मे ज्ञानायैवातियत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिम् शरणमयति यस्तस्य मुक्तिः कराग्रे पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपाचारुताभ्यां निर्विण्णः कर्ममार्गे खलु विषमतमे त्वत्कथादौ च गाढं जातः कामानयि भुवनपते नैव शक्नोमि तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्या भजं स्तान् पुष्णीयां भक्तिमेव त्वयि हृदयगते मङ्क्षुनङ्क्ष्यन्ति सङ्गाः कश्चित् क्लेशार्जितार्थक्षयविमलमतिर्नुद्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहावा चेतो मे दुःखहेतुस्तदिह गुणगणम् भावयत्सर्वकारी इत्युक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम् ऐलः प्रागुर्वशीं प्रत्यतिविवशमनाः सेवमानश्चिरन्तां गाढं निर्विद्य भूयो युवतिसुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिम् प्राप्य पूर्णः सुखतरमचरत् सङ्गम् भक्तोत्तम् सङ्क्रिया पवनपुरपते हन्त मेरुन्धिरोगान् श्री हरे नमः